यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः। ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः। समं मातृभिरस्त्युग्र शस्त्रपातातिभीषणम्। पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जातः सहस्रशः। वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रितमसुरेश्वरम्। वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवहि सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः। शक्त्या जघान कौमारी वाराही च तथासिनी माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम्।